हरिः ॐ। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा। उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा। उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। मातः समस्त जगताम् मधुकैटभारेः पक्षा विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनि श्रितजन प्रियदानशीले श्रीवेङ्कटेशजयिते तव सुप्रभातम्। मातः समस्त जगताम् मधुकैटभारेः वक्षा विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनि श्रितजन प्रियदानशीले श्रीवेङ्कटेशजयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले। इति शङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथजयिते दयानिधे। अत्यादिसप्तऋषजः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदायपादयुगमर्चयितुम् प्रपन्नाः। शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितम् विबुधास्तुवन्ति। भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलपूकद्रुमादिषु मनोहरपालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तम पञ्चरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्ता सलीलमथकेलिशुकाः पठन्ति। शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्रे प्रकर्षमधुरस्वनजा विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाषा समग्रमसकृत्करचाररम्यम्। शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चावली च मकरन्धरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदध्रिमिमच्छमाने घोषालयेषु दधिमन्थन तीव्रघोषाः रोषात्कलिम् विदधते गगुभश्च कुम्भाः। शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रगतानि वर्गाः हर्तुम् श्रियम् कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रति तीव्रनादम्। शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिका प्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्च सरन्तनाद्याः द्वारे वसन्ति वरवेत्र हतोत्तमाङ्गाः। श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशैलगरुडाचल वेङ्कटाद्रिनारायणाद्रिवृषभाद्रिवृषाद्रिमुख्याम् आख्याम् त्वदीयवदतेरनिशम् वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेश कृतानुधर्म रक्षोऽम्बुनाथपमानधनाधिनाथाः बद्धाञ्जलि प्रविलसन् निज शीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। घाटीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हजाधिराजाः स्वस्वाधिकार महिमाधिकमर्धयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यसौरिस्वर्भानुकेतु दिविषत्परिषत्प्रधानाः त्वद्दासदासचरमावधि दासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्ष निदान्तरङ्गाः कल्पागमाकलनया पुलताम् लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीम् परमाम् श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयाधिगुणामृताब्धे देवाधिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तम वासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुह कुड्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृतेकमठकोल नृसिंहवर्णिन् स्वामिन् परस्वत तपोधन रामचन्द्र शेषांश रामयतु नन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। एलालवङ्गघनसार सुगन्धतीर्थम् दिव्यम् वियत्सरिति हेम घटेषु पूर्णम् धृत्वाद्य वैदिक शिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्तानुदेति विगतानि सरोरुहाणि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः श्रीवैष्णवास्ततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादयः सुरवराः समहर्षयस्ते सन्तः सनन्दनमुखास्तव योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैक सिन्धो संसार सागर समुत्तरणैकसेतो वेदान्त वेद्य निज वैभव भक्त भोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैक सिन्धो संसार सागर समुत्तरणैकसेतो वेदान्त वेद्य निज वैभव भक्त भोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थम् वृषाचलपतेरिह सुप्रभातम्। ये मानवाः प्रतिदिनम् पठितुम् प्रवृत्ताः तेषाम् प्रभातसमये स्मृतिरङ्गभाजाम् प्रज्ञाम् परार्थसुलभाम् परमाम् प्रसूते कमलाकुचोजुगकुङ्कुमतो निजतारुणितातुलनीलतनो। कमलायतलोचनलोकपते विजयी भव वेङ्कटशीलपते। कमलाकुचूचुक कुङ्कुमतो निजतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशीलपते। सचतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवत मौलिमणे शरणागत वत्सल सारनिधे परिपालय मामृतशैलपते। अतिवेलतया तव दुर्विषहैरनुवेल कृतैरपराधशतैः भरितम् भरितम् वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमते जनताभिमताधिगतानरतात् परदेवतया गतितान् निगमैः कमलादजितान्न परङ्गलजे। कलवेणुरवावस गोपवधूशतकोटिवृतात् स्मरकोटिसमात् प्रतिवल्लभिकाभिमतात् सुखदात् वसुदेव सुतान्न परङ्गलजे। अभिराम गुणाकर दासरथे जगदेकधनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलधे। अवनीतनया कमनीय करन्दजनीकर चारु मुखाम्बुरुहम् रजनीधर राजतमो विहरम् महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखादभमोघदरम् अपहाय रघुद्भवन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदाम्भोजयुग्म प्रणामेच्छया सेवां करोमि। सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषानशेषान् विहितान् हरे क्षमस्वत्वं शैलशिखामणे। ईशानां जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीम् तद्वक्षस्थलनित्यवासरसिकां रक्षां संवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। ईशानां जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीम् तद्वक्षस्थलनित्यवासरसिकां दक्षान्ति संवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन् कृपा जलनिधे कृत सर्वलोक सर्वज्ञ शक्तरतवत्सल सर्वशेषिन् स्वामिं सुशील सुलभाश्रित पारिजात श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। आनूपुरार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभगतौ समसन्निवेशौ सौम्यौ सदानुभवने विनवानुभाव्यौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। नद्यो विकासि समुदित्परसान्द्रराग सौरभ्य निर्भर सरोरुग साम्यवार्ताम् सम्यक् श्रुताः विलेखयन्तौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। रेखामजध्वज सुधाकलशातपत्रवज्राङ्कुशाम्बुरुह कल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। ताम्रोदरद्विधिपराजित पद्मरागौ बाह्यैर्महोभिरभिभूत महेन्द्रनीलौ उद्यन्नकांसुविरुदस्तदशाङ्गपादौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। सप्रेम भीति कमलाकर पल्लवाभ्यां संवाहनेऽपि सपदि क्रममाददानौ। कान्ताववाङ्मनसगोचर सौकुमार्यौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। लक्ष्मी महीधरनुरूपनिजानुभावनीलादिदिव्यमहिषीकर पल्लवानाम् आरुण्य सङ्गमनतः किल सान्द्ररागौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। नित्यानमद्विधिशिवादि किरीटकोटि प्रत्युक्तदीप्तरवरत्र महप्रलोहैः नीराजना विधिमुदारमुपाददानौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। विष्णोः पदे परमजिद्युदित प्रशंसौ यौ मध्व उत्सजिति भोग्यदयाभ्युपात्तौ भूयस्तदेतिरवपाणितल प्रतिष्ठौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशदारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति। भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। मन्मूर्ध्निकालियफले विकटाटवीडु श्री वेङ्कटाद्रिशिखरे शिरसि स्मृतीनाम् चित्तेऽप्यनन्यमनसां समवाहितौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। अम्लानरिष्टतवनीतलकीर्णपुष्पौ श्री वेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिल मनोनयनौ तवैतौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। प्रायः प्रपन्न जनता प्रथमावगाह्यौ मातुस्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्पर तुला मधुरान्तरौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्य पदाम्बुजेन संसारतारगतयार्द्रदृगञ्जलेन सौम्योपयन्तृमुनिराममदर्शितौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। श्रीषष्टिजा घटिकजा त्वदुभाय भावे प्राप्ते त्वयि स्वयमुपेज दया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यं स्याङ्किङ्करो गिरीश न जातु मह्यम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्री वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्री वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सद्वलोकानां वेङ्कटेशाय मङ्गलम्। श्री वेङ्कटाद्रिशृङ्गाङ्ग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयव सौन्दर्य सम्पदा सर्वचेतसाम् सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वदेहिने सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। आकालतत्त्वमष्टान्तमात्मनामनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायस्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। स्रग्भूटाम्बरहेतीनां सुतमावामूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः। सर्वैश्च पूर्वैराचार्यैः सत्कृताजास्तु मङ्गलम्।